व्यस्तता नास्ति, लॉकडाउन अस्ति, अतः बहु बहु दबाव नास्ति बहु। नमो नमः महोदयः, प्रणमामि। प्रणमामि आचार्य। सम्प्रति अन्यत्र अंतर्जाल माध्यमेनैव अस्माकं झारखण्डस्यैव संस्कृतभारत्याः एकः अन्यः कार्यक्रमः चतुर्वादनतः प्रचलति। तत्र विलम्बः जायते, अत एव बहवः जनाः तत्र संयुक्ताः सन्ति। अहमपि तत्रैव आसम्। तत्र श्लोकपाठप्रतियोगिता जाता अस्ति। तस्याः प्रतियोगितायाः अद्य समापनम्। तत्र अनेके कार्यक्रमाः सन्ति। तत्र अस्माकं रांची विश्वविद्यालयस्य यः संस्कृतविभागाध्यक्षः अस्ति डॉक्टर मोहन गोप महोदयः, सः अध्यक्षतां करोति। पुनश्च मान्या मधुलिका वर्मा महोदया सा धन्यवाद ज्ञापनं करिष्यति, या पूर्व संस्कृत विभागाध्यक्षः अस्ति। पुनश्च अस्माकं प्राध्याध्यक्षः या डॉक्टर ताराकान्त शुक्लः अस्ति, सः तस्य मुख्य वक्तृरूपेण भाषणमासीत्। तत्तु समाप्तमस्ति। इत्थं तत्र बहवः जनाः भारती द्विवेदी तु अत्र आगतवती, परन्तु सापि तत्र आसीत्, अहं दृष्टवान्। इत्थम् अनेके जनाः तत्र संयुक्ताः सन्ति, तथापि अत्र ये आगताः सन्ति अस्माकं तु समयः सञ्जातः अस्ति, अत एव तस्य आरम्भः भवेत्। आं महोदय। संस्कृत भारती सर्वेभ्यः नमः। संस्कृत भारती झारखंड द्वारा आयोजित 7 दिवसीय कार्यक्रमे अस्मिन् 7 दिवसीय कार्यक्रमे अहं सर्वेषां ज्येष्ठानां भ्रातॄणां सखाणां च स्वागतं करोमि। अत्र ये उपस्थिताः सन्ति तेषां सर्वेषां कृते पुनः स्वागतं कृत्वा अहम् अद्य कार्यक्रमस्य प्रारम्भे मङ्गलाचरणार्थम् अहं श्रीमन्तं राहुल कुमार महोदयं सादरं प्रार्थयामि। अयं महोदयः सम्प्रति उत्क्रमित +2 उच्चविद्यालयः बरघुटुवा पत्रातु यः रांच्यां स्थितः अस्ति, तत्र महोदयः +2 शिक्षकरूपेण कार्यं कुर्वन्तः सन्ति एते महोदयाः। पुनः स्वकीये पठने समये स्वर्णपदकाः अपि आसन् एते महोदयाः। इदानीम् अहं महोदयान् मङ्गलाचरणार्थं निवेदयामि। श्रीमन्तः राहुल कुमार महोदयाः। श्रीमन्तः राहुल कुमार महोदयः, भवतां म्यूट् अस्ति इदानीं। राहुल कुमारः अस्ति किम्? आं महोदय, तत्र आसीत्। अस्ति महोदय, अस्ति। तेषां म्यूट् अस्ति महोदयः। अनम्यूट् अस्ति, अनम्यूट् कृत्वा वदतु। जी महोदय। सर्वेभ्यो नमो नमः। नमो नमः।
महोदय ध्वनि गच्छति वा? आम नमः। जी जी। नीलाम्बुजश्यामलकोमलाङ्गं सीता समारोपितवामभागं पाणौ महासायकचारुचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये श्रीरामदूतं शरणं प्रपद्ये। धन्यवादः। धन्यवादाः महोदयाः। इदानीं संस्कृतभारती झारखण्डद्वारा आयोजिते कार्यक्रमे अस्यां सप्तदिवसीयायां व्याख्यानमालायाम् अद्य द्वितीयं दिनम् अस्ति। अद्यतनविषयः अस्ति संस्कृतवाङ्मये विमानविज्ञानम् इति विषयः अस्ति। संस्कृतवाङ्मये विमानविज्ञानम्। अस्य विषयस्य ये वक्तारः सन्ति ते महोदयाः सन्ति सम्मान्याः अस्माकं पूजनीयाः गुरवः श्रीमन्तः प्रोफेसर् डॉक्टर चन्द्रकान्त शुक्ल महोदयाः। एभ्यः महोदयैः वयं ह्यः अपि एतेषां महोदयानां वचनं श्रुतवन्तः स्मः। पुनः एतेषां महोदयानां एतेभ्यः महोदयेभ्यः वयं परिचिताः स्मः, तथापि ये नूतनाः सन्ति तेषां कृते अहं पुनः परिचयं कारयितुम् इच्छामि। एते महोदयाः सम्प्रति संस्कृतभारत्यां झारखण्डबिहारयोः क्षेत्राध्यक्षाः सन्ति। पुनः पूर्वं संस्कृत स्नातकोत्तर संस्कृत विभागे रांची विश्वविद्यालये विभागाध्यक्षाः आसन्। पुनः कामेश्वर सिंह दरभंगा विश्वविद्यालये प्रतिकुलपतयः आसन्। पुनः एते महोदयाः भारते मूर्धन्यविद्वत्सु अपि मूर्धन्याः गण्यन्ते। इदानीम् अहं यत् विषयः अस्ति अद्यतनविषयः तस्य विषयस्य उपरि अहम् आचार्यान् महोदयान् व्याख्यानस्य कृते सादरं प्रार्थयामि, निवेदयामि। श्रीमन्तः महोदयाः। धन्यवादः। बहु सम्यक् रूपेण मङ्गलाचरणं कृतं राहुल कुमारेण। अस्तु, अद्य मम विषयः अस्ति संस्कृतवाङ्मये विमानविज्ञानम्। मया वस्तुतः एकः लेखः लिखितः अस्ति, सः अस्ति संस्कृतसाहित्ये में विमानविज्ञानम्। एषः लेखः हिन्दी भाषायाम् अस्ति। तदनुसारमेव अद्य विषयस्य स्थापनं करिष्यामि। परन्तु भवता उक्तमस्ति संस्कृतवाङ्मये विमानविज्ञानम्। वस्तुतः वाङ्मयोः मध्ये किं भेदः अस्ति? प्रायः वयं द्वयोः मध्ये भेदं न कुर्मः, पर्यायरूपेण द्वयोः व्यवहारं कुर्मः। परन्तु अस्माकं संस्कृते ये केचन शब्दाः सन्ति,
ते सर्वेपि शब्दाः यद्यपि परस्परं पर्यायवाच्यरूपेण सन्ति, शिवस्य अनेकानि नामानि सन्ति, परन्तु सर्वत्रापि अभिप्राय प्रकटने अर्थ प्रकाशने भेदः अस्ति। इदं वैशिष्ट्यमस्ति अस्माकं संस्कृतभाषायाः। यतोहि सर्वे शब्दाः धातुजाः सन्ति, क्रियारूपेण निष्पन्नाः सन्ति। अतः एव या क्रिया भवति सा क्रिया कस्यापि विशिष्टस्य अर्थस्य प्रतिपादनं करोति। अतः एव सर्वेपि शब्दाः किञ्चित् विशिष्टम् अर्थं बोधयन्ति। तथैव अत्र वाङ्मय इति शब्दः यः अस्ति, साहित्यशब्दः अस्ति, द्वयोः मध्ये भेदः अस्ति। वाङ्मय इति शब्दस्य यदि वयं विच्छेदं कुर्मः, वाक्मय, वाक् अर्थात् वाणी, तर्हि वाण्या यद् युक्तं भवति तद् वाङ्मयं भवति। अरे साहित्यमपि तु वाण्या युक्तं भवति, परन्तु साहित्यं यद् भवति तत् किमपि लिखितरूपेण भवति, परन्तु वाङ्मये अलिखितमपि रूपं भवितुमर्हति। यथा अस्माकं वेदाः ये सन्ति ते पूर्वं श्रुतिरूपेण आसन्, परन्तु तेषां लेखनं तु जातमेव नासीत्। तर्हि श्रुतिपरम्परायां यदा पर्यन्तम् एते आसन् तदा ते वाङ्मयरूपेण आसन्। इत्थमेव वाङ्मय साहित्ययोर्मध्ये कश्चित् भेदः कर्तुं शक्यते। एषः विषयः मम प्रतिपाद्यः नासीत्, परन्तु अकस्मात् अस्य उल्लेखः आगतः। यतोहि मम लेखः यः अस्ति हिन्दीभाषायां, तत्र अस्ति संस्कृत साहित्य में विमान विज्ञान। भवता तु उक्तं संस्कृत वाङ्मय विमान विज्ञानम्। अतः एव द्वयोः मध्ये मया पार्थक्यं यदस्ति तस्य विवेचनं किञ्चित् कृतमस्ति। अस्तु, प्रकृतिविषयं प्रति आगच्छामः। अत्र अस्ति किम्, अस्माकं शास्त्रेषु तत्र वेदाः अपि सन्ति। वेदेष्वपि एतादृशी सूचना प्राप्यते यत् विमानादिकं किमपि आसीत्, परन्तु तत् विमानं किं वास्तविकम् आसीत्, यतोहि अस्याः परम्परा तु लभ्यते नहीं। पुनश्च अस्माकं बहवः ग्रन्थाः विलुप्ताः जाताः सन्ति। तर्हि कथम् इदं स्वीकुर्मः यत् विमानशास्त्रम् अस्माकं भारते आसीत्, आसन्न वा? सर्वप्रथमं वयं जानीमः यत् राइट बान्धवः 17 डिसेम्बर् दिवसे 1903 मध्ये, अर्थात 3+9 ख्रीस्ताब्दे विमानस्य प्रथमवारम् उड्डयनं कृतवन्तः राइट बान्धवः। अधुना सम्पूर्णे विश्वे अस्यैव पाठः भवति, परन्तु वास्तविकी स्थितिः एषा अस्ति यत् ततः 8 वर्षपूर्वम् एकः आसीत् शिवकर बापूजी तलपडे महोदय। सः 1895 मध्ये 95+18 ख्रीस्ताब्दे
तेन मुम्बय्यां चौपाटी मध्ये विमानस्य प्रयोगः कृतः। तस्य विमानं मानवरहितम् आसीत्, परन्तु विमानं तु आसीदेव। तद् विमानं प्रायः उपरि 15 फीट् पर्यन्तं गतमासीत्। तस्य प्रदर्शनं यदा सः कृतवान् आसीत् तदा शतशः जनाः तत्र आसन्। तेषु महत्वपूर्णाः आसन् केचन। ते सन्ति तस्मिन् समये मुम्बय्यां यः उच्च न्यायालयः आसीत् तस्य न्यायाधीशः महागोविन्द रानाडे महोदयः, गायकवाडस्य राजा अर्थात् बरोदा यस्य सय्याजीराव गायकवाडः, पुनश्च मुम्बय्याः महाराजः अपि तत्र आसीत्। इत्थं बहवः जनाः तत्र आसन्। सः स्वकीयं विमानं तत्र चालितवान्। तस्य नाम तेन दत्तम् आसीत् मरुत्सखा। वयम् अस्य अर्थं ज्ञातवन्तः, मरुत्सखा इति। अधुना एषः विषयः बहु गोपनीयः नास्ति। सम्प्रति अहं चिन्तयामि प्रायः 15 वर्षपूर्वं चलचित्र जगति एकं चलचित्रमपि एतस्मिन् विषये आगतमस्ति। सर्वे भवन्तः पश्यन्तु। तस्य चलचित्रस्य नाम अस्ति हवाई जादा इति। तर्हि हवाई जादा मध्ये एषः विषयः विस्तरेण विवेचितः अस्ति। अस्तु, भारते विमानशास्त्रस्य अनेके ग्रन्थाः रचिताः। तेषां सूची प्राप्यते। बहवः ग्रन्थाः तु लुप्ताः एव सन्ति, परन्तु केषाञ्चन ग्रन्थानां नामोल्लेखः प्राप्यते। तेषु केचन सन्ति नारायण ऋषि द्वारा रचितं विमानचन्द्रिका, शौनक ऋषि प्रणीतं व्योमयान तंत्रम, गर्गम मुनिकृतं यंत्रकल्पायन बिंदुः, भरद्वाज ऋषेः यंत्र सर्वस्वम्, अंशुतंत्रम, आकाशशास्त्रम च, वाचस्पति रचितं खेतयान प्रदीपिका, चाक्रायणी निर्मितं व्योमयानार्कः, अगस्त्य प्रणीतं शक्तिसूत्रम, ईश्वर विरचितं सौदामिनी कला तथा ढुंडीनाथ रचितः व्योमयत्नार्क प्रकाशः। एतेषां ग्रन्थानाम् उल्लेखम् अहं प्राप्तवान्, परन्तु अन्येपि ग्रन्थाः सन्ति। तेषां ग्रन्थानाम् अहं नाम प्राप्तवान्। ते ग्रन्थाः एते सन्ति, परन्तु अन्येपि ग्रन्थाः सन्ति। अधुना एषः विषयः अस्ति यत् किम् एते ग्रन्थाः उपलभ्यन्ते न। अस्तु, एतस्मिन् विषये अग्रे विचारः अस्ति। वयं जानीमः यत् न केवलं भारते अपितु समग्रे विश्वे ये ग्रन्थाः विरचिताः सन्ति तेषु वयं तु स्वीकुर्मः यत् निश्चयेन सर्वप्रथमः ग्रन्थः ऋग्वेदः एव अस्ति। तर्हि ऋग्वेदस्यापि बहुषु मन्त्रेषु विमानस्य उल्लेखः अस्ति। तत्र 16 सूक्ते तस्य तृतीये मन्त्रे एका कथा आगच्छति। तत्र या कथा अस्ति तत्र अस्ति किं, यः नृपतिः तुग्रः
शत्रूणाम् उपरि विजयं प्राप्त्यर्थं स्वकीयं पुत्रं भुज्युं, तस्य नाम अस्ति भुज्यु, भुज्युं महासागरतः पारं प्रेषितवान्। किन्तु सः तत्र गतवान्, परन्तु तत्रैव सः निबद्धः जातः। तदा सः अश्विनी कुमारयोः प्रार्थनां कृतवान्। वयं जानीमः यत् अश्विनी कुमारौ स्तः, अर्थात् एकः नास्ति अपि द्वौ स्तः। प्रश्नं करोमि किम्, द्वयोः नाम किमस्ति, कोऽपि कथयिष्यति? दसरः नासत्यः। दसरः नासत्यश्च। तर्हि द्वौ अपि आगतवन्तौ। तत्र यत् विमानम् आसीत् तद् विमानं जले अपि चलति स्म, जलं मध्ये अपि चलति स्म, पुनश्च आकाशे अपि चलति स्म। तस्य उल्लेखः अस्ति तुक्रोः भुज्युमश्विनोदमेथे मेघे रयिं तस्मिन् ममृमा अवाहा तमूहथुर्नौभिरात्मन्वतिभिरन्तरिक्ष पृथ्वीरपोदकाति। इत्थं तस्मिन् मन्त्रे अत्र तस्य उल्लेखः अस्ति तस्याः कथायाः। अग्रिमे मन्त्रे अस्ति यत् अश्विनी कुमारौ अतिवेगेन इतः गत्वा दिवसत्रये रात्रिदिवं दिनरात्रिदिवं तौ प्रस्थानं कृतवन्तौ गतवन्तौ। अर्थात् तिस्रः रात्र्यः त्रयश्च त्रीणि च दिनानि तत्र व्यतीतानि। तदा तौ प्राप्तवन्तौ भुज्युपार्श्वे। तत्र रथः उल्लिखितः अस्ति। रथे 6 अश्वाः आसन्। ये अश्वाः पक्षिवत् उड्डयनं कुर्वन्ति स्म। तत्र अस्ति मन्त्रः तिस्रः क्षपास्त्रिरहाति व्रजद्भिर्वासत्या भुज्युमुहतुः पतङ्गैः समुद्रस्य धन्वन्नार्द्रस्य पारे त्रिभिरथैः शतपद्भिः षडश्वैः। वस्तुतः अत्र 6 अश्वानाम् उल्लेखः अस्ति। इत्थं वयं वक्तुं शक्नुमः यत् 6 अश्वाः अर्थात् 6 अश्वशक्तिसम्पन्नं विमानम् आसीत् इति कल्पनां कर्तुं शक्यते। यतोहि वेदेषु यत्र तत्र अश्वशब्दस्य उल्लेखः गति अर्थस्य बोधकरूपेण नास्ति। अर्थात् गतेः मापनार्थम् अपि अश्वस्य चर्चा तत्र क्रियते। इत्थं तत्र यत् विमानमस्ति तत्र आकाशे अपि उड्डयनं करोति, पुनश्च समुद्रे अपि तरणं करोति। इत्थं तद् विमानम् आसीत्। यदा अहं बालकः एव आसम्, अर्थात् प्रायः 50 वर्षपूर्वम्, इत्थं विमानस्य रचनां वैज्ञानिकाः कृतवन्तः आसन्। तत् विमानं होवर्क्राफ्ट् इति उच्यते स्म। अधुना होवर्क्राफ्ट् इत्यस्य उल्लेखः न जायते, परन्तु तस्मिन् समये अर्थात् प्रायः 50 वर्षपूर्वम् इत्थम् एकं विमानम् आगतमासीत् यत् विमानं जले अपि चलति स्म, आकाशे अपि उड्डयनं करोति स्म। अस्तु, तुग्रस्य यः पुत्रः भुज्युः आसीत् तस्य केन प्रकारेण निस्तारः अभवत्
तस्य उल्लेखः अन्यत्रापि ऋग्वेदस्य मन्त्रेषु अस्ति। एकादश प्रथमस्य इव मण्डलस्य सप्तदशोत्तर एकशतस्य चतुर्थे मन्त्रे अपि एषः विषयः अस्ति, यत्र अश्विनी कुमारौ केन प्रकारेण तत्र गतवन्तौ पुनः भुज्योः पिता तुग्रः तस्य तयोः केन प्रकारेण प्रशंसां कृतवान्। अस्तु, ऋग्वेदस्य अन्येषु मन्त्रेषु अपि ऋभुगणानां चर्चा अस्ति। ये ऋभुगणाः एव अश्विनी कुमारयोः कृते रथप्रदानं कृतवन्तः आसन्। इदं विमानं प्रग्रहं विना, वल्गया विना, लगाम के बिना, प्रग्रह अपघः इति शब्दः तेनैव आगतः अस्ति। चतुर्षु दिक्षुषु भ्रमन्ति स्म, यत्र चक्रत्रयम् आसीत्। अयं मन्त्रः चतुर्थे मण्डले अस्ति। चतुर्थे मण्डले 37 सूक्ते प्रथमः मन्त्रः। ऋग्वेदस्य अन्यस्मिन् मन्त्रे पूषं देवतायाः यानं यस्ति तदपि अन्तरिक्षेषु समुद्रेष्वपि गच्छति। तत् यानं सुवर्णमयम् आसीत्। षष्ठे मण्डले 58 सूक्ते तृतीयः मन्त्रः। एकस्मिन् अन्यस्मिन् मन्त्रे तुग्रस्य भुज्योः च घटना वर्णिता अस्ति, यत्र यः ऋषिः अस्ति सः भारद्वाज बार्हस्पत्यः अस्ति। तस्य नाम एतदर्थम् अहं कथयामि, यस्य भरद्वाजस्य अग्रे उल्लेखम् अहं करिष्यामि इति। भरद्वाजः एव महत्वपूर्णः अस्ति, अस्माकं प्रतिपाद्यः अस्ति। अस्तु, स्वामी दयानंद सरस्वती अतीव एकस्मिन् दूरदर्शने अहं स्वामी दयानंद विषये विस्तरेण ज्ञातवान्, यत् सः 1876 मध्ये 77 ख्रीष्टाब्दे तेन चतुर्वेद भाष्य भूमिकायाः रचना कृता। तत्र तेन लिखितमस्ति यत् ऋग्वेदे इत्थम् 11 मन्त्राः सन्ति यत्र विमानस्य संकेतः प्राप्यते। सः लिखति यत् यस्य विमानस्य चर्चा तत्र प्राप्यते तत् विमानम् आकाशे अपि गमनं करोति, पृथिव्याम् अपि गमनं करोति, पुनश्च समुद्रे अपि गमनं करोति। अस्तु, आधुनिके काले भरद्वाज प्रणीतं यत् विमान शास्त्रं प्राप्यते, इदं प्राप्यते। एकं शास्त्रम् अधुना प्राप्यते, यस्य पाण्डुलिपेः अन्वेषणं कृतवान् अनेकल सुब्बाराव शास्त्री महोदय। तस्य जन्म आसीत् 1866 मध्ये। 67 ख्रीष्टाब्दे तस्य जन्म आसीत्। इदं पुस्तकं वस्तुतः भरद्वाजस्य यः बृहत् ग्रन्थः अस्ति, यन्त्र सर्वस्वं तस्य भागः अस्ति। सम्पूर्णं यन्त्र सर्वस्वम् अधुना न प्राप्यते। स्वामिनः दयानंद सरस्वतिनः 1875 मध्ये, अहम् उक्तवान् यत् 1876 मध्ये सः चतुर्वेद भाष्य भूमिकायाः रचनां कृतवान्, परन्तु 1875 मध्ये अर्थात् ततः एक वर्ष पूर्वं तेन एकं पुस्तकं लिखितमस्ति, ए ट्रीटीज ऑन ऋग्वेद। ए ट्रीटीज ऑन ऋग्वेद। तेन तत्र विमान शास्त्रस्य उल्लेखः कृतः अस्ति, यस्य यन्त्र सर्वस्य। वस्तुतः अहम् इदम् एतदर्थं कथयामि यत् राइट बन्धवः ये सन्ति ते 20 शताब्द्यां
विमानस्य उड्डयनं कृतवन्तः, परन्तु ततः पूर्वं यन्त्रसर्वस्वस्य प्राप्तिः जाता अस्ति। अर्थात् पूर्वं तु अस्माकं पार्श्वे ग्रन्थः आसीत्। अस्तु, यस्य यन्त्रसर्वस्वस्य विवरणं प्राप्यते तस्मिन् विषये सूचना अस्ति यत् तत्र 5,000 सूत्राणि आसन्, यानि सूत्राणि 40 अध्यायेषु पुनः 100 अधिकरणेषु विभक्ता आसन्। तत्र स्वामी बोधानन्दस्य वृत्तिः प्राप्यते। तत्र प्रायः बोधानन्दस्य वृत्तौ 3,000 श्लोकाः प्रायः सन्ति। अयमेव ग्रन्थः वैमानिक प्रकरण रूपेण अथवा विमान शास्त्र रूपेण प्राप्यते। तत्र बोधानन्दस्य या वृत्तिः प्राप्यते तस्मिन् बोधानन्दः सा लिखति, निर्मत्य तद्वेदाम्बुधिं भरद्वाजो महामुनिः नवनीतं समुद्धृत्य यंत्र सर्वस्वरूपकं प्रायच्छत् सर्वलोकानां ईप्सितार्थ फलप्रदम्। तस्मिन् चत्वारिंशतिकाधिकारे संप्रदर्शितं नाना विमान वैचित्र्य रचना क्रमबोधकम् अष्टाध्यायैर्विभजितं शताधिकरणैर्युतं सूत्रैः 500युक्तं व्योमयान प्रधानकं वैमानाधिकरणम् उक्तं भगवता स्वयम्। अयम् अंशः प्राप्यते, इदं पुस्तकमस्ति। अस्तु, गुरुकुल कांगड़ियां हरिद्वारे एकः स्वामी ब्रह्ममुनि परिव्राजकः अस्ति। सः 1918 मध्ये 1890 ख्रीष्टाब्दे विमान शास्त्रस्य पाण्डुलिपिं बड़ौदायां संस्कृत महाविद्यालयः अस्ति, ततः सः प्राप्तवान्। द्वितीयं तेन अग्रिमे वर्षे पूना कालेजे तस्य एका अन्या प्रतिलिपि प्राप्ता। तस्य संपादनं, तस्य हिंदी अनुवादं च सर्वप्रथमं तेन 1958 मध्ये 850 ख्रीष्टाब्दे तेन कृतं। तस्यैव संशोधनं कृत्वा द्वितीयं प्रकाशनं 1977 मध्ये तेन कृतमस्ति। स्वामिनः एते ये सन्ति ब्रह्ममुनि परिव्राजकाः, ते कृतवन्तः सन्ति यत् तत्र पारिभाषिक शब्दाः ये सन्ति, पारिभाषिक शब्द विषये पूर्वम् उक्तवान् अस्मि यत् पारिभाषिक शब्दाः ये कथ्यन्ते, ये कस्यापि एकस्य शास्त्रस्य किञ्चित् महत्वपूर्णं विषयं ज्ञापयन्ति। यथा रस शब्दः, यः अपि अहम् उक्तवान्, रस शब्दः भोजन शास्त्रे भिन्न अर्थ, रस शब्द काव्य शास्त्रे भिन्न अर्थ। यह अस्माभिः दृष्टं यत् रस शब्द आयुर्वेद शास्त्रे भिन्नम् अर्थं विनक्ति, तथैव पारिभाषिक शब्दाः किञ्चित् विशिष्टम् अर्थं ज्ञापयन्ति। इत्थं तेषां पारिभाषिक शब्दानां यथासम्भवं विश्लेषणं कृतवान् अस्ति सः द्वितीय संस्करणे 1977 मध्ये यत् प्रकाशितमस्ति। अत्र आयुर्वेदीय औषधीनां तु सः सम्यक् रूपेण विवेचनं कृतवान्, यतोहि सः संस्कृतस्य विद्वान् आसीत्, परन्तु तत्र यन्त्रदृष्ट्या वैज्ञानिक दृष्ट्या ये शब्दाः आसन् तस्य वर्गीकरणे सः बहु सफलः न जातः। अस्यैव ग्रन्थस्य एकः भागः अस्ति व्योमयानाधिकारी, यत्र उक्तमस्ति यत् ये विमानचालकाः भवन्ति ते विमानचालकाः कथं भवेयुः। केवलं विमानचालकानां कृते
द्वात्रिंशत् निर्देशाः सन्ति। केवलं विमानचालकानां कृते 32 निर्देशाः सन्ति। अयमेव अंशः कन्नड साहित्यस्य एकः प्रसिद्धः विद्वान् मनु इति नाम्ना प्रसिद्धः अस्ति, परन्तु तस्य पूर्णं नाम अस्ति पी.एन. रङ्गन्। सः वस्तुतः अभियन्ता अस्ति आसीत्, अधुना तु सः सम्भवतः न स्यात्। तेन द 32 सीक्रेट्स् नामकेन बोधानन्दवृत्त्यनुरूपम् आङ्ग्लव्याख्यायाः पुस्तकं प्रकाशितं कृतम्। अधुना सः भवेत् एव। तस्य पुस्तकं प्रायः 16 वर्षपूर्वं नई दिल्लीतः विमल बुक्स इंटरनेशनल इत्यतः प्रकाशितमस्ति। तत् पुस्तकं मम हस्ते अस्ति। ये सर्वे द्रष्टुम् इच्छन्ति। इदं पुस्तकम् अस्ति द 32 सीक्रेट्स्। तत्र 32 रहस्यानाम् उल्लेखः अस्ति, यत् विमानचालकाः केन प्रकारेण विमानचालनं कुर्युः, तत्र के अवधेयाः विषयाः भविष्यन्ति इति। अस्य पुस्तकस्य प्राक्कथन रूपेण बंगलोर इत्यस्य इंडियन इंस्टीट्यूट ऑफ साइंस इत्यस्य एरोस्पेस इंजीनियरिंग विभागस्य अध्यक्षः डॉक्टर एस.एम. देशपांडे लिखति यत् संभवतः वृत्तिकारः बोधानन्दः 8वीं शताब्दी ईस्वी पूर्व ख्रीस्त पूर्व आसीत्, अर्थात प्राय 28 वर्ष पूर्व आसीत्। परन्तु एषः विषयः स्वीकार्यः न वा इति भिन्नः स्यात्। तर्हि इत्थं यन्त्रसर्वस्वस्य यरचयिता भविष्यति भरद्वाजः, सः तु बहु पूर्वं भवेत्। अतएव वेदेषु ऋषिरूपेण यस्य अहम् उक्तवान् आसम् भरद्वाजः बार्हस्पत्यः, सः भरद्वाजः यदि भवेत् तर्हि तु यन्त्रसर्वस्वस्य रचना प्रायः 3000 वर्ष पूर्वं जातम् आसीत् इति भवतु न। अस्यां वृत्तौ अर्थात् बोधानन्दस्य या वृत्तिः अस्ति, अत्रापि बोधानन्दस्य वृत्तिः अस्ति। तत्र बोधानन्दवृत्तौ विमानशास्त्रे प्रायः 100 रचनानां सूचना अस्ति। अर्थात् विमानशास्त्रस्य पूर्वं 100 ग्रन्थाः जाताः सन्ति इति बोधानन्दः कथयति, जिसमें यत्र लोहतन्त्रं, दर्पण प्रकरणं, शक्तितन्त्रम् आदि उल्लेख्याः सन्ति। यस्य ग्रन्थस्य अहम् उल्लेखं करोमि, तत्र विमानचालकानां कृते ये निर्देशाः सन्ति, तत्र प्रथमं सूत्रमस्ति वेगसाम्यात् विमानोन्नजानमिति। अत्र अस्ति, अर्थात् विमानं किं भवति? तत्र उच्यते यत् पक्षिवत् यत् आकाशे उड्डयनं करोति तत् विमानम्। अस्यैव सूत्रस्य व्याख्यां कुर्वता बोधानन्देन विमानस्य स्पष्टीकरणं दत्तमस्ति। तत्र तेन लल्लस्य, नारायणस्य, पुनश्च शङ्खस्य उल्लेखः कृतः अस्ति। तत्र यद्यपि मया अत्र हिंदी भाषायां लिखितमस्ति, परन्तु अत्र तु संस्कृतेन अस्ति। अतएव भवन्तः सर्वे संस्कृतस्य सन्ति, अतएव संस्कृतम् एव अत्र स्थापयामि। तत्र लल्लः कथयति विशोपमानं गमने येषामस्ति खमण्डले, खमण्डले आकाशमण्डले, ते विमाना इति प्रोक्ता यानशास्त्र विशारदैः।
नारायणः कथयति पृथिव्यप्स्वन्तरिक्षेषु खगवद् वेगतः स्वयं यः समर्थो भवेत् गन्तुं स विमान् इति स्मृतः। शङ्खः कथयति स्थानात् स्थानानन्तरं गन्तुं यः समर्थः खमण्डले स विमान् इति प्रोक्तो यानशास्त्र विशारदैः। विश्वम्भरः कथयति सः तु किञ्चित् अग्रे कृत्वा कथयति देशात् देशान्तरं तद्वत् द्वीपात् द्वीपान्तरं तथा लोकाल् लोकान्तरं चापि योऽम्बरे गन्तुमर्हति स विमान् इति प्रोक्तः खेटशास्त्रविदाम्बरैः। एवं विमान शब्दार्थम् उक्त्वा शास्त्रानुसारतः अथेदानीं तत्रस्य विचारः सप्रतिष्ठितः। इत्थं तत्र विमानस्य किं लक्षणं भवति इत्यस्मिन् विषये अत्र विचारः अस्ति। अस्मिन् विमानशास्त्रे ये वैमानिकानां कृते अर्थात् विमानचालकानां कृते ये 32 रहस्याः उक्ताः सन्ति तेषां नामानि सन्ति। केवलं नामग्रहणं करोमि। अत्र तु विस्तरेण उल्लेखः अस्ति। यान् अत्र केवलं नाम उल्लेखं करोमि। मान्त्रिक तांत्रिक कृतक अंतराल गूढ़ दृश्य अदृश्य परोक्ष अपरोक्ष संकोचन विस्तृत विरूपकरण रूपांतर स्वरूप ज्योतिर्भाव तमोमय प्रलय विमुख तार महाशब्द विमोहन लंघन सार्पगमन चापल सर्वतोमुख पर शब्द ग्राहक रूपाकर्षण क्रियाग्रहण दिक् प्रदर्शन आकाशकार जलद रूप स्तब्धक कर्षण। इत्थं 32 रहस्यानाम् उल्लेखः अस्ति। सः अत्र भरद्वाजः कथयति यत् यः एतान् रहस्यान् ज्ञास्यति स एव विमानचालकः भवितुमर्हति। तत्र एकः उल्लेखः एषः अपि अस्ति यः विमानचालकः भवेत् सः न्यूनातिन्यूनं दिवाकाले 5 वारं भोजनमपि कुर्यात्। अस्तु, तत्र 32 रहस्यानाम् उल्लेखः अस्ति, परन्तु 31 यन्त्राणां तत्र उल्लेखः अस्ति। एकतन्त्र 31 यन्त्रेभ्यः विमानस्य चालनं भवति स्म। तत्र केचन उल्लेख्याः सन्ति। विश्वक्रियादर्पण, परिवेश क्रिया यंत्र, शब्दाकर्षण यंत्र, शक्त्याकर्षण यंत्र, दिशादर्शी यंत्र, वक्र प्रसारण यंत्र, अपस्मार यंत्र, तमोगर्भ यंत्र इत्यादयः। अधुना प्रश्नः आगच्छति यत् विमानस्य उड्डयनं कथं भवति स्म? तत्र ऊर्जा स्रोतः कः? तत्र उक्तमस्ति यत् 4 भवितुमर्हन्ति। के तर्हि वनस्पति तैलेन यत् सम्प्रति पेट्रोल इत्यादिकं भवति तथैव किमपि वनस्पतिना तैलं भवति स्म, तेन तस्य उड्डयनं क्रियते स्म। अधुनापि वैज्ञानिकाः संलग्नाः सन्ति यत् पेट्रोल इत्यस्य स्थाने कस्य पदार्थस्य प्रयोगः करणीयः, तत्र वनस्पतिद्वारा ते परीक्षणार्थं विलाः सन्ति। अस्तु, जठरोपा इत्यस्य तैलं जठरोपा। द्वितीयम् अस्ति भारत इत्यस्य ऊष्मया, मर्करी वेपर इति आङ्ग्लभाषायां कथयितुं शक्यते। पुनश्च सौर ऊर्जया। चतुर्थं च अस्ति वातावरण ऊर्जया, अर्थात् वायोः ऊर्जां प्राप्य। इत्थं 4 ऊर्जा स्रोतसः भवन्ति इति तत्र उल्लेखः अस्ति। इत्थं 31 प्रकारेषु विमानशास्त्रस्य उल्लेखः अस्ति।
तत्र तत्र केषां धातूनां प्रयोगः भवेत् इत्यस्मिन् विषये हैदराबादस्थ श्रीराम प्रभु डॉक्टर श्रीराम प्रभु यंत्राधिकरणं दृष्ट्वा तत्र वर्णितानां यन्त्राणां यन्त्रस्थ धातूनां सः परीक्षणम् आरब्धवान्। हैदराबादे सः वैज्ञानिकः संस्कृतज्ञः सः कर्मचारिभिः मिलित्वा सहकर्मिभिः मिलित्वा PM बिरला साइंस सेंटर इत्यत्र तेषां धातूनां परीक्षणं कृतवान्। तत्र सः बहु आश्चर्यकरं ज्ञानं प्राप्तवान्। तेन उदाहरणरूपेण कथयामि, तमोगर्भलौह इत्यस्य उल्लेखः तत्र अस्ति, यत्र तमोगर्भलौह तेन विमानं दृश्यं न भवति, तस्य प्रयोगं सः कृतवान्। तत् सः धातुः वर्णे कृष्णवर्णीयः भवति, अतीव कठोरः भवति, कंसंट्रेटेड सल्फ्यूरिक एसिड इत्यनेनापि तस्य गलनं न भवति, तथैव पंचलौह इत्यस्यापि सः परीक्षणं कृतवान्। एतस्मिन् विषये सेवक संघस्य एकः महत्वपूर्ण अधिकारी अस्ति, मान्यः सुरेश सोनी महोदय। सः स्वकीय पुस्तके भारत में विज्ञान की उज्ज्वल परंपरा, वस्तुतः समय अधिकः जायमानः अस्ति, अन्यथा अत्र मम पार्श्वे एकः ग्रन्थः अस्ति टाइड ऑफ इंडिया इति, तत्रापि विमान विषये किञ्चिदस्ति। सः अपि विषयः श्रावणीयः अस्ति, केवलं तस्य श्लोकद्वयं श्रावयामि, यद्यपि मया चिन्तितमासीत् अस्य वर्णनमपि करिष्यामि, भवतु अधुना समयः नास्ति। अत्र आङ्ग्लभाषायां तस्य विस्तरेण व्याख्या अस्ति। अथ वैमानिकान् लोहान् अनुक्रमिष्यामः सौमक सौण्डालिक मौक्तिकाश्चैतत् सम्मेलनादुष्मपाः षोडशा भवन्ति इति ते वैमानिकाः। अत्र अस्ति किं, धातुत्रयम्, तर्हि धातुत्रयाणां परस्परं मेलनेन मिश्रित धातुरूपेण षोडश धातूनां निर्मितिः जायते। इत्थम् अत्र षोडश धातूनाम् उल्लेखः अत्र प्राप्यते। पुनः एकः श्लोकः अस्ति, उष्णं भरोष्ण ओष्ण अनराजाम्लतृद्वियः पञ्चघ्नोग्नित्रिधारहनः गरलघ्नाम्लहनो विश्वम्भर विशल्यकृत् द्विजमित्रश्च वातमित्रश्चेतीत्यादि। अत्र लिखितमस्ति यत् महर्षि भारद्वाजस्य बृहत् विमानशास्त्रमस्ति, तत्र लोहाधिकरणम्। अत्र तु पूर्णं नास्ति, अत्र तु केवलं विमानचालकानां कृते 32 रहस्यानाम् उल्लेखः अस्ति, परन्तु लोहखण्डे यः उल्लेखः अस्ति तस्य विवेचनं तत्र जातमस्ति। अस्तु अस्तु, सः सोनी महोदय लिखति, सुरेश सोनी महोदय, तांबा आधारित इस मिश्र धातु की विशेषता यह है कि इसमें शीशे का प्रमाण 7.95% है, जबकि अमेरिका में भी अमेरिकन सोसाइटी ऑफ मेटल्स ने कॉपर बेस्ड मिश्र धातु में शीशे का अधिकतम प्रमाण 0.35, अत्र अस्ति 7.95, तेन कृतमस्ति 0.35 से 3% तक संभव है। इस प्रकार 7.95 शीशे के मिश्रण वाली यह धातु अनोखी है।
तीसरी धातु आरण है। यह तांबा आधारित मिश्र धातु है जो रंग में पीली और कठोर तथा हल्की है। अस्मिन् विषये पुनः सुरेश सोनी लिखति। बीए बिरला साइंस सेंटर के डायरेक्टर डॉक्टर बीजी सिद्धार्थ ने इन धातुओं को बनाने में सफलता की जानकारी एक पत्रकार परिषद में देते हुए बताया कि इन धातुओं को बनाने में खनिजों के साथ विभिन्न औषधियां, पत्ते, गोंद, पेड़ की छाल आदि का भी उपयोग होता है। इसके कारण जहां इनकी लागत कम आती है वहीं कुछ विशेष गुण भी उत्पन्न होते हैं। सुरेश सोनी महोदय सूचयति यत् मुंबई स्थिते IIT इत्यस्य डॉक्टर महेश शेरोनः अस्य ग्रन्थस्य पदार्थत्रयस्य अन्वेषणं विस्तरेण कृतवान् अस्ति। ते चुंबक लिखति ये चुंबक मणि जो वह गर्भ यंत्र में काम आती है और उसमें परावर्तन रिफ्लेक्शन में अधिक कैप्चर करने का गुण उनमें विद्यमान है। विमान शास्त्रे दर्पणाधिकरणं नामकम् अधिकरणम् अस्ति। तस्य गुणानां वर्णनं कुर्वन् वाराणस्याः डॉक्टर NG डोगरे महोदय इंडियन नेशनल साइंस एकेडमी इत्यस्य सहयोगेन जमशेदपुरे अत्रैव अस्माकं झारखण्डे तत्र नेशनल मेट्रोलॉजिकल लेबोरेटरी इत्यस्य यः निदेशकः तस्मिन् समये आसीत् प्रोफेसर पी रामचंद्र राव। तस्य सहयोगेन कार्यं कृतवान्। पश्चात् सः रामचंद्र राव काशी हिंदू विश्वविद्यालय कुलपतिः अपि जातः आसीत्। सः तत्र प्रकाशस्तम्भनभिद् लौह इत्यस्य विस्तरेण विवेचनं सः कृतवान्। अतेन इंफ्रारेड प्रकाश किरणानां तत्र प्रत्यावर्तनं केन प्रकारेण भवति इति अस्य विषयस्य विवेचनं वयं प्राप्नुमः। अनेन प्रकारेण भारते वयं प्राप्नुमः। विमानशास्त्रस्य बृहती परंपरा अस्ति, परन्तु वस्तुतः एतस्मिन् विषये विस्तरेण ज्ञानं न प्राप्यते। पुनश्च मध्ये परंपरा विच्छिन्ना आसीत्, परन्तु अहम् अन्ते केवलम् एकं विषयं स्थापयितुम् इच्छामि यत् निश्चयेन अस्माकं पार्श्वे विमानशास्त्रस्य उल्लेखः तु आसीदेव। सः शिवकर बाबूजी तलपडे महोदय अस्ति। सः उक्तवान् आसीत् यत् अहं तु भरद्वाज मुने यन्त्रसर्वस्वद्वारा एव विमानस्य रचनां कृतवान् अस्मि। तस्य 8 वर्षानन्तरं राइट बन्धवः विमानं प्रदर्शितवन्तः, परन्तु ततः पूर्वं तु बहु पूर्वं अस्माकं शास्त्रेषु उल्लेखः अस्त्येव। अतएव निश्चयेन अस्माकं पार्श्वे विमानशास्त्रम् आसीत्, विमानम् आसीत्, विमानशास्त्रम् आसीत्। विमानस्य निर्माणे जनाः सक्षमाः आसीत्। अत्र किञ्चित् भिन्नतया एकं विषयं स्थापयामि। पंचतन्त्रे एकः श्लोकः आगच्छति। तत्र पंचतन्त्रस्य तस्मिन् श्लोके 8 प्रकारकाणाम् उड्डयनस्य विधिः दत्ता अस्ति। सः श्लोकः अस्ति संपातं विप्रपातं च महापातं निपातनं वक्रं तिर्यक् तथा चोर्ध्वम् अष्टमं लघुसंज्ञकम्। तत्र अस्ति संपात, अस्य हिंदी भाषायां शीघ्रतया कथयामि, समान भाव से उड़ना जिसमें पंख नहीं हिले। विप्रपात, पंख हिलाकर उड़ना। महापात, ऊंचे उठकर तेजी से उड़ना। निपात, नीचे नीचे उड़ना। वक्र, तिरछे तिरछे उड़ना। तिर्यक, तिरछे होकर अर्थात करवट लेकर उड़ना। ऊर्ध्व, कुछ ऊपर होकर उड़ना। और लघु संज्ञक, तेजी से उड़ना। इत्थम अनेन प्रकारेण अस्माकं पंचतंत्रे अपि उड्डयनस्य विधेः उल्लेखः अस्ति। इत्थं निश्चयेन अस्माकं भारते वर्षे विमानस्यापि च उल्लेखः आसीत्। अस्तु,
मम वक्तव्यं समाप्तम्। अधुना यदि कस्यापि प्रश्नः स्यात्। बहु शीघ्रतया मया बहु विषयः यः आसीत् तस्य नमो नमः महोदयः, अहं पप्पू कुमारः अस्मि। यथा भवद्भिरुक्तमस्ति अत्र षोडशोत्तर एकशतं सूक्ते विमानस्य उल्लेखः अस्ति ऋग्वेदे। तर्हि तस्य मण्डलं किम् अस्ति? कस्मिन् मण्डले, प्रथमे वा दशमे? प्रथमे मण्डले 116 117 द्वयोर्मध्ये। आं, प्रथमे एव। आं महोदय। पुनः चतुर्थे अपि अस्ति, षष्ठे अपि अस्ति। इत्थम् एकादश सन्ति। येषां प्रेषणस्य नमो नमः गुरुवर्येभ्यः। शैलेशमिश्रं किञ्चित् वक्तुम् तदेव भवता चर्चा कृता श्रीमतां श्रीयुत बापूजी कल्पळे महोदयस्य। सः तु केवलं विमानं नहि निर्मितवान्, अपि तत् दर्शनमपि कृतवान्। तस्य प्रमाणं साक्षात् अस्ति। मुम्बयां सागरतटे सः प्रदर्शनं कृतवान्। मुम्बय्यां सागरतटे सार्धसहस्रफुटं यावत् आकाशे तद् विमानं चालयित्वा उड्डयनं कारयित्वा प्रादर्शयत्। अस्य विमानोड्डयनस्य यत् प्रदर्शनं कृतं तस्य द्वौ प्रसिद्धौ साक्षिणौ अपि आस्ताम्। तयोः प्रथमः प्रख्यातो राष्ट्रभक्तः न्यायाधीशः महादेव गोविन्द रानडे महोदयः, द्वितीयस्य भवान् विलम्बेन आगतः। पूर्वमेव द्वयोः पूर्वमेव दत्तमस्ति। सय्याजी गायकवाड महोदय न्यायाधीशः द्वयोः उल्लेखः पूर्वमेव। उल्लेखः तत्र भण्डारे विशेषस्य मध्ये प्राप्यते। भण्डारकर ओरिएंटल रिसर्च इंस्टीट्यूट मध्ये तत्र एनल्स ऑफ भण्डारकर ओरिएंटल रिसर्च इंस्टीट्यूट यदस्ति तत्र तस्य उल्लेखः अस्ति। तस्य उल्लेखः अस्ति। नहीं, बहुत हवाई ज्यादा चलचित्रमपि निर्मितम्। भवतु तो सुनील कुमार कश्यप, नमो नमः। पुनः श्वः तु वदतु भो सुनील। घण्टा अभ्यन्तरे भवान् सर्वं विमानशास्त्रम् अस्मान् पाठितवान्, अतः भूयो भूयो धन्यवादः। विषये एकः अभियन्ता अस्ति दिव्यशानु पाण्डेयः। सः विषये पठिष्यति। अहमपि दर्शकरूपेण पठिष्यामि। कुमार मिश्रः अधुना कोऽपि एकस्मिन् दिवसे चतुर्थे भविष्यति। भवतु नाम प्राप्तिपाठः भवेत्। आम्,
किञ्चित् वक्तुमिच्छामि महोदय। इतोपि येषां केषामपि प्रश्नः अस्ति चेत् प्रष्टव्यम्, अन्यथा शान्तिमन्त्रः भविष्यति इदानीं। धन्यवादाः महोदयाः। संस्कृतवाङ्मये प्रायः एषा एव धारणा अस्ति यत् केवलं संस्कृतवाङ्मये कथादयः एव सन्ति, किमपि विज्ञानविषयः तकनीक् विषयः न सन्ति। किन्तु यथा भवद्भिः संस्कृतवाङ्मये ये विषयाः संस्कृतवाङ्मये एकता विषय बहुत आं महोदयः। ध्वनिः सम्यक् नास्ति। आम्, इदानीं गच्छति महोदयः? आम्, यथा भवद्भिः संस्कृतवाङ्मये ये विषयाः सन्ति विज्ञानविषयाः, तेषु विषयेषु विज्ञानम् एषः विषयः अस्ति, तस्य व्याख्या भवद्भिः कृता अस्ति। अनेन अस्माकं ये शोधछात्ररूपेण ये अत्र नियोजिताः सन्ति, तेषु मध्ये संस्कृतवाङ्मये विज्ञानविषयस्य उपरि शोधकार्यं भवेत्। अस्य कार्ये किञ्चित् सरलता आगच्छति एव अहम् इति चिन्तयामि। पुनः अद्य भवद्भिः यथा विवेचितः विषयः इदं यत् उपस्थापितः आसीत्, सः विवेचितः। पुनः स्वः तु ये वक्तारः सन्ति ते अभियन्ताः ये सन्ति। अतः वयं स्वः पश्यामः यत् अभियन्ताद्वारा एव वयं शृणुमः यत् कथं विज्ञानं संस्कृतवाङ्मये संस्कृते च अस्ति। स्वस्तन् विषयः अस्ति संस्कृतं विज्ञानं च इति। षष्ठे अपि आम्, इदानीं ये अत्र सन्ति तेषां कृते अहं सूचयामि यत् श्वः वयं निश्चयेन अत्र भवामः, यतोहि श्वः अभियन्ता एव अस्माकं वक्तारः सन्ति, अस्माकं मध्ये आगमिष्यन्ति। विषयमस्ति संस्कृतं विज्ञानं च इति। इदानीम् अहम् अस्य कार्यक्रमस्य अन्ते, अस्य समापनार्थम् अहं तस्य अन्ते अद्यतन शान्तिमन्त्रं कारयितुम् अहं श्रीमन्तम् अजित् नारायण महोदयं निवेदयामि। एते महोदयाः सम्प्रति शान्तिमन्त्रं कुर्वन्ति। महोदयाः। नमः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। धन्यवादः। धन्यवादः। पुनः धन्यवादः महोदय। नमो नमः। प्रणमामि। नमो नमः। नमो नमः महोदय।